इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचिका निधिः तिवारी। आदौ मुख्यवार्ताः। प्रधानमन्त्री श्री नरेन्द्र मोदी अद्य रूस ऑस्ट्रिया देशयोः च त्रिदिवसीयाधिकारिकयात्रायाः प्रथमे चरणे मॉस्को नगरं प्राप्तवान्। झारखण्ड विधानसभायाम् अद्य हेमन्त सोरेन सर्वकारेण विश्वासमतम् अधिगतम्। मुम्बय्याः विविधेषु भागेषु अद्य अत्यधिकवृष्ट्याः कारणेन सामान्यं जनजीवनं प्रभावितं जातं। भारतर्तु विज्ञानविभागेन सुरक्षादृशा नारङ्गसञ्चेतनापि प्रख्यापिता। अपि च 7 वारपर्यन्तं विश्वविजेता द्वितीयवरीयता प्राप्तः च नोवाक जोकोविचः अद्य रात्रौ षोडशचक्रके द्वन्द्वे 15 वरीयता प्राप्तेन डेनिस होल्गर रून् इत्यनेन सह स्पर्धां करिष्यति। अथ वार्ताः विशदीकृत्य। प्रधानमन्त्री श्री नरेन्द्र मोदी अद्य रूस ऑस्ट्रिया देशयोः त्रिदिवसीय आधिकारिकयात्रायाः प्रथमे चरणे मॉस्को नगरं प्राप्तवान्। तत्र प्राप्तेरनन्तरं मॉस्को विमानपत्तने श्रीमोदिनः भव्यं राजकीयं स्वागतं जातम्। अस्मिन् अवसरे रूसदेशस्य उपप्रधानमन्त्रिणा डेनिस मन्टुरोव इत्यमुना तत्रैव विमानपत्तने उपस्थाय श्रीमोदिनः अभ्यागमनं सत्कृतम्। रूसदेशं प्रति प्रस्थानात् पूर्वं प्रधानमन्त्रिणा श्रीमोदिना एकस्मिन् सामाजिकसञ्जालीय सन्देशे लिखितं यत् यात्रेयं रूसदेशेन ऑस्ट्रियादेशेन च साकं सम्बन्धानां प्रगाढीकरणे एकः समुत्कृष्टः अवसरो भविष्यति। एताभ्यां देशाभ्यां साकं भारतस्य मित्रता समयस्य निकषे सुदृढं जातमस्ति। श्रीमोदी उक्तवान् यत् सः एतयोः देशयोः निवसद्भिः भारतीय समुदायस्य जनैः समम् अपि सम्भाषणार्थं पर्युत्सुकी भवति। रूसदेशे प्रधानमन्त्री श्रीमोदी 22 भारत-रूस वार्षिक शिखर सम्मेलने भागं भजिष्यति। अपरत्र असौ ऑस्ट्रिया देशस्य प्रथमयात्रायां गमिष्यति। अस्माकं वार्ताहरो वर्णयति यत् भारत-रूस सम्बन्धानां विषये प्रधानमन्त्री प्रावोचत् यत् तेन राष्ट्रपतिः व्लादिमीर पुतिनेन साकं द्वैपाक्षिक सहयोगस्य सर्वे अपि पक्षाः समीक्ष्यन्ते। सहैव श्रीमोदी विभिन्न क्षेत्रीयेषु वैश्विकेषु च विषयेषु स्वीयं दृष्टिकोणमपि विनिमयीकरिष्यति। झारखण्ड विधानसभायाम् अद्य हेमन्त सोरेन सर्वकारेण विश्वासमतम् अधिगतम्। झारखण्ड मुक्तिमोर्चायाः नेतृत्वयुतस्य संयुतेः 45 विधायकैः विश्वासप्रस्तावस्य पक्षे मतदानम् आचरितम्। अतः पूर्वं मुख्यमन्त्री हेमन्त सोरेनः राज्यविधानसभायां विश्वासप्रस्तावं प्रस्तुतवान्, यस्मिन् भूरि चर्चाः सञ्जाताः। मतविभाजनस्य अवसरे विपक्षेण भृशं कोलाहलः समाचरितः। सोरेन सर्वकारं विरुध्य घोषोच्चारणं कृतम्। विश्वासमतस्य अनन्तरं सदनम् अनिश्चितकालावधये स्थगितं जातम्। 48 वर्षीयः सोरेनः कथितभूमिप्रवञ्चनायाम् अवैधधनाहरणप्रसङ्गे प्रत्याभूतिप्राप्तेरनन्तरम् एकसप्ताहाभ्यन्तरे जुलाई 4 मुख्यमन्त्रित्वेन शपथवचनं स्वीकृतवान् आसीत्। अत्रान्तरे मुख्यमन्त्रिणा मन्त्रिमण्डलस्य विस्तारीकरणप्रसङ्गे 2 कांग्रेसदलीयौ नेतारौ एकश्च झारखण्डमुक्तिमोर्चायाः नेता मन्त्रिमण्डले समावेशिता सूच्यन्ते इति। मुम्बय्याः विविधेषु भागेषु अद्य 300 मिलीमीटर मितायाः अत्यधिकवृष्ट्याः कारणेन सामान्यं जनजीवनं प्रभावितं जातम्। अत्यधिकवृष्ट्या मुम्बय्याः अपि च उपनगराणां निम्नक्षेत्रेषु जलम् एकत्रितम् अभवत्। नगरस्य जीवनरेखाः उपनगरीय रेलसेवाः अपि सङ्कटग्रस्ताः सन्ति। वडाला मानखुर्दयोः मध्ये हार्बर पट्टिकायां रेलयानानि अस्थायिरूपेण स्थगितानि। एतदतिरिच्य बसयानसेवामार्गाः परिवर्तिताः। विद्यालयेषु महाविद्यालयेषु च प्रथमसत्राय अवकाशः अपि उद्घोषितः।
मुम्बई विश्वविद्यालयस्य कतिपय परीक्षाः अपि स्थगिताः। अत्रान्तरे भारतर्तु विज्ञान विभागेन मुम्बई नगर्यां महतीं वृष्टिं समीक्ष्य नारंग संचेतनापि प्रख्यापिता। संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयम् आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ च न्यूज़ ऑन AIR इति चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। अरुणाचल प्रदेश नागालैंड राज्ये समेत्य देशस्य पूर्वोत्तरीय भागेषु धारासारवृष्टेः पूर्वानुमानः कृतः ऋतुविज्ञान विभागेन। आकाशवाण्या सह सम्भाषमाणः ऋतुविज्ञान विभागस्य वरिष्ठः वैज्ञानिकः सोमासेन रायः विज्ञापितवती यत् अद्य मध्यभारतस्य अनेकानि क्षेत्राणि अत्यधिकवृष्टेः अवलोकनार्थं साक्षिणो भविष्यन्ति, अपि च पूर्वोत्तरभारतेऽपि महती वृष्टिः भविष्यत्येव। नेता प्रतिपक्षः राहुल गान्धी स्वीयैकदिवसीय यात्रान्तर्गतं मणिपुरं सम्प्राप्तवान्। असौ अद्य प्रातः असमस्य कछार क्षेत्रं सम्प्राप्य राज्यस्य जलप्लावनेन प्रभावितैः जनैः सह मेलनं कृतवान्। तदनु असौ मणिपुरस्य जिरीबाम जनपदं प्रति अगच्छत्। तत्रासौ जनपदे हिंसया प्रभावितैः परिवारैः सह वार्तां कृतवान्। इम्फालस्य यात्रानन्तरं श्रीगान्धी चूराचान्दपुरं प्रति गतवान्। इम्फालस्य प्रस्थानात् पूर्वं कांग्रेस नेता एषः मणिपुरस्य राज्यपालेन अनुसुईया उइके इत्यनया सहापि मेलनं करिष्यति। शीर्षन्यायालयः नीट परीक्षा सम्बद्धानां नैकासां याचिकानां वादश्रवणं कुर्वन्नस्ति। अत्रावसरे न्यायालयेन प्रोक्तं यत् परीक्षायाः निरस्तीकरणं अन्तिमोपायः स्यात्, किन्तु पुनः परीक्षायाः आदेशात् प्राक् प्रश्नपत्राणाम् उद्घाटनस्य उत्सज्ञानं नूनं कर्तव्यम्। अस्मिन् वादश्रवणे ऐषमो नीट परीक्षायां कथितानाम् अनियमिततानां कदाचाराणां च आरोपविषयिण्यः पुनः परीक्षा योजनार्थं निर्देशप्रदानविषयिण्यश्च याचिकाः अपि समाविष्टाः आसन्। मुख्यन्यायाधीशस्य DY चन्द्रचूडस्य, न्यायमूर्तेः JB पारदीवाला वर्यस्य, न्यायमूर्तेः मनोज मिश्रस्य च न्यायपीठेन आहत्य 38 याचिकानां वादश्रवणं विधीयते। पीठमिदं सर्वादौ तासां याचिकानां श्रवणं कृतवत् यासु याचिकासु परीक्षाणां कदाचारस्य कारणेन पुनः परीक्षायाः आयोजनं याचितम् आसीत्। एतदनन्तरमेव NTA इति राष्ट्रिय परीक्षाभिकरणस्य केन्द्रस्य च वादाः श्रोष्यन्ते। मध्यप्रदेशे अद्य राज्यमन्त्रिमण्डलस्य संक्षिप्तविस्तारे राज्यपालेन मंगूभाई पटेल वर्येण रामनिवास रावताय मन्त्रिमण्डलीय मन्त्रित्वेन शपथवचनं कारितम्। सम्प्रति राज्यमन्त्रिपरिषदि संहत्य 31 मिताः मन्त्रिणः सञ्जाताः। अस्मिन् अवसरे मुख्यमन्त्री डॉ मोहन यादवः अन्ये च मन्त्रिमण्डलस्य सदस्याः उपस्थिताः आसन्। श्रीरावतः येन अद्य नूतनमन्त्रित्वेन पदगोपनीयतायाः शपथवचनं स्वीकृतं, सः चम्बलक्षेत्रस्य वरिष्ठो नेता वर्तते। असौ विजयपुर आसनात् षट्कृत्वः विधायकत्वेन प्रचितः अस्ति। अत्रेदमपि ध्येयम् अस्ति यत् श्रीरावतः कतिपयमासपूर्वमेव कांग्रेसदलात् त्यागपत्रं प्रदाय भाजपादले समाविष्टः आसीत्। जम्मूकश्मीरे कश्मीर स्वास्थ्य सेवा निदेशालयेन श्री अमरनाथ यात्रायै एका विशिष्टा पोनी इति रुग्णवाहन सेवा प्रचालिता, या हि तीर्थयात्रिभ्यः तेषां यात्रावधौ चिकित्सकीय सौविध्यानि प्रदास्यति। स्वास्थ्य चिकित्सा शिक्षा सचिवस्य डॉ सैयद आबिद रशीद शाहस्य मार्गदर्शने कश्मीर स्वास्थ्य सेवा निदेशकस्य डॉ मुश्ताक अहमद राथरस्य अस्य पदक्षेपस्य यात्रिभिः प्रशंसा कृता। इति वार्ताः।